श्रीभृङ्गीकृत शिवक्षमास्तोत्रम् शिवरहस्यान्तर्गते स्कन्द उवाच। हृष्टां देवीं तदावीक्ष्य भृङ्गिः साम्बं महेश्वरं तुष्टावदेव्या देवेशं स भृङ्गे विनयात् सदा। भृङ्गे उवाच। क्रूरं दुष्टतमं विनष्टमनसं भ्रष्टं शठं निष्ठुरं निर्लज्जं कृपणं कृतघ्नमशुचिं बहुवासनं हिंसकम् आशापाशशतप्रबन्धमनसं दुष्कीर्तिभाजं जडं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम्। क्षुद्रं दुर्भगमल्पसत्त्वमलसं भग्नाव्रतं रागिणं भीरुं ताम्बिकपक्षकं व्यसनिनं पापात्मकं सूचकम् आदिव्याधिनिपीडितं जडधियं सद्भिः सदा निन्दितं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम्। मूर्खं बालमतिं स्वधर्मरहितं धर्मार्थहीनं खलं कामान्धं क्षणिकं तदर्थनपरं दौःशील्यजन्मस्थलं सर्वलोब्धमसत्यनिष्ठमधमं प्रज्ञायशो वर्जितं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम्। आकाङ्क्षाशयमार्यवृत्तिविमुखं क्षीणं गुरुद्वेषिणं धूर्तं दुर्गुणमत्यशुद्धहृदयं सर्वत्र सन्देहिनं दीनं पापरतं समस्तविषयेष्वासक्तमन्यायिनं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम्। स्वप्नेऽप्युत्तमगन्धपुष्पनिकरैरीशार्चना वर्जितं ध्यानाध्येयविचारणाविरहितं तुच्छं सदोच्छृङ्खलं दारिद्र्यास्पदमात्मवैरिवशगं तापत्रयस्यास्पदं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम्।
माया ग्रस्त समस्त वृत्ति कुशलम् सत्संग विद्वेषिणम् दुसंग प्रियमप्रतिष्ठ वचनम् कामातुरम् तस्करम् शैव ज्ञानपराङ्गमुखं खलजना व्यापारपारं गतम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् दुर्मर्यादमते प्रवृद्ध जरसं सद्वृत्ति से वारिपुं सद्धर्मादि समुत्सुके गुरुजने मान्येषु चात्युद्धतम् शिष्टा निष्टकरं क्रियापरिचितम् दुष्टप्रतोष्टे पदम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् कर्मादेस्तु ते कारणं परमहानिन्दाकरं निन्दितम् लुण्टाकं पतितं विपर्ययगत स्वान्तं सदा याचकम् वैकल्यापगतं सुकार्यनिचयम् सर्वापदां संचयम् वैकल्यापगताशु कार्यनिचयम् सर्वापदां संचयम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् कृत्या कृत्य विचारवर्जितमतिं व्रात्यं महाकातरम् दुर्बोधिं मदपानमत्सरदियं दुर्वृत्तवृत्त्याश्रयम् मिथ्याज्ञानिनमात्मकण्टकमलम् लोकत्रये निन्दितम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् दुष्कर्मा प्रचय प्रभिन्न हृदयं क्लेशैश्च संपीडितं चार्वाकं कुमतिं कुशेलमनसं कार्पण्यजन्मस्थलम् भार्या पौत्र गृहादिसक्तमनसं गाम्भीर्यधैर्यद्विषं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् आत्मज्ञानविहीनमात्मविमुखं सर्वात्मभावद्विषं संकल्पैर्बहुभिर्विभिन्नहृदयं द्वैतप्रसक्तं सदा
मर्माच्छिद्वचनं कठोरहृदयं मित्रद्रुहं क्षुद्रकं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् चित्तक्षोभकरं कलत्रहृदयं शङ्कापदं लोलुपं सारासारविचारहेन मनसं नीचक्रियं नीरसम् मत्तोन्मत्तनिकृष्टदुष्टचरितं शोच्यं वृथालापिनं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् सत्यत्यागदया क्षमा समदमाद्यर्थानभेज्ञानकम् देव ब्राह्मण गोत्र जाति तिथि पितृज्ञातात्मका पूजनम् विश्वस्तेष्वपकारवञ्चनपरैर् मैत्रेक् परं दुर्जयं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् मत्वा धर्ममतिं कदर्थ न परम् को मत्समोऽस्मिन् भवे दित्येवं बहुजल्पिनं कुवपुषं पापाश्रितं राक्षसम् दृष्ट्वा दृष्टसुखे क्षणं तव मदात् त्यक्त्वा शिवाराधनं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् दुष्पूरस्वककुक्षिपूरणपरं भारं भुवः केवलं दासे मे पखरस्वभावमपटुं सम्माननाभाजनं रिक्तं बालमदीर्घसूत्रिणमलं हृच्छल्यभूतं सतां कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् मार्जाराकुविकस्वकुक्कुटकपे क्रोडाभिवृत्तिं सदा तीर्थद्वांक्षमनर्थकम्पि निहिते संतापिनं दुस्सहम् त्यक्तोपायमपायकाङ्क्षिणमहो शुद्धप्रियं चापलं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् अस्पृश्यं विकलं कर्दयमखिलै दोषैर्विमुक्तं
स्वकीर्यैतम् पापेष्ठं विषयेषु सक्तमनसम् त्याज्यं विवादास्पदम् चिन्ताशोकपरितचेतसमलम् सर्वाशुभानां पदम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् अत्यावेशनमुत्तमस्थितिमताम् सत्याग्निनां नास्तिकम् रन्ध्रान्वेषणमन्दमोकबधिरम् शम्भोस्तु विश्वात्मनः माहात्म्यश्रवणस्तु ते क्षणविधौ माहेश्वरा वत्सलम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् भ्रष्टं सर्वजुगुप्सितं परहित व्याघातिनं तामसम् सम्भ्रान्तं चपलं विचारविहित व्यापारवेद्वेषणम् शम्भो त्वत्पदभक्तिहीन मनसम् मूढं समात्मद्विषम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् दोषावासमतिं प्रमादितमतिं क्षुत्रिज्वराभ्यर्दितं स्वप्नेऽप्यत्र परोपकाररहितं सर्वाहितं दुर्बलं लोके सत्परिहार्य निन्दितमहा दुःखप्रदैकेन्द्रियम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् किं वाचा बहुविस्तरेण भगवन् मत्सन्निभो भूतले भूतो नास्ति विभो भविष्यति पुमान् निर्भाग्यचूडामणि तस्मादीदृशमात्मवञ्चनपरम् त्रैलोक्यरक्षामणे कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् सर्वश्रेष्ठगुणैकभाजनमहो सर्वोत्तमेषोत्तमम् संख्येयार्थगुणैकभाजनमलम् कष्टातिकष्टप्रियम् श्रीकाश्रीकमतेन्द्रियस्य वशगम् निसंशयं संगिनम् कारुण्याकर भोः पितः पशुपते दोषाकरं
पाहि माम् विण्मोत्रकृमिमांसशोणितमयम् मेदोऽस्थिमज्जात्मकम् दुर्गन्धैकनिधिं जरापरिगतम् वातादिदोषास्पदम् दृष्ट्वापि स्वकलेवरं कृशमयम् तवारेक्तं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् विष्ठावेष्टकुजन्तुनिष्ठमशुचिं स्वाभाव्यतो नश्वरम् कुष्ठक्षाण्यविशोचिकाज्वरशिरः शूलादिवेगास्पदम् ज्ञात्वापि स्वशरीरमत्र तु सदा सम्प्रीतियुक्तं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् स्वात्माधारतया स्थितां निजतनुं बाल्ये तथा यौवने वृद्धत्वेऽपि बहुप्रकारविकृतिं प्राप्तां समीक्ष्यापि च तत्रात्मन्यतिरागिणं त्वयि कृते स्वान्यानुरक्तं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् देहं क्षालनलेपनादिविधिना संस्पृश्य योग्यार्थवत् छिन्नं क्लिन्नमहाव्रणं नवमुखं नित्यं स्रवन्तं मलम् तं दृष्ट्वाप्यतिरागिणं च नरके नूनं सरागं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् लोकेत्यन्तपवित्रतामुपगतं यद् पञ्चगव्यादिकं तद्देहोत्थकफास्तिरो मरुदिरस्नायादिसंस्पर्शतः स्यादेवाशुचि तद्विबुध्य च सदा तद्देहसक्तं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् स्वस्यार्योनिचयस्य मद्यत इमाओ नित्यं निशावासराओ जाग्रत् स्वप्न सुषुप्ति सुस्थितिमतः स्वल्पायुषः खण्डकम् गच्छतावद बुद्धय च सहिता सत्कर्मण्यरक्तं पशुं कारुण्याकर
कारुण्याकर भो पितः पशुपते दोषाकरं पाहि माम् सर्पैः खण्डपयो मदोप्रभृतिकम् त्यक्त्वा तृणान्यपि गौः यद्वत् शाश्वत सांभवोक्त महिमा नन्दानपेक्षं सदा शंभो वैषयिके सुखेति विरसे तुच्छेति सक्तं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् धूमे कुङ्कुमगन्धकाङ्क्षिणमहो तोयार्थिनं वामराओ तैलान्वेषिणमश्वचूर्णनिचये मैत्यर्थिनं दुर्जने दुर्बोधिं त्रिगुणात्मके मलनिधौ क्षेत्रे सुखे प्सुं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् देवानामपि मारुतस्य च विभो गम्यं न यत्तत्र तो स्वैरं गच्छति मे मनो नहि तदा चित्तं तवाङ्घ्रिद्वये दर्तोस्तच्च नियन्तुमुच्च सुखदो नैवासमर्थं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् वेदैरप्यखिलैर्महेश बहुशो वेदान्तशास्त्रादिभिः व्याप्ये चिन्मय एक ईश्वर इति प्रोक्ते त्वयि त्वत्पदे चित्तं दर्तुमशक्तमात्मवचनैः व्यापारहीनं पशुं कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् ज्ञानाज्ञानदया दया शमदमात् सम्मोहमोहानते ख्याति भया भया सुख सुखा हिंसामनस्तुष्टयः भूतानां भवदाज्ञयैव विधिना नित्यं भवन्ते ध्रुवम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् भावा भाव भवा भवामृत विषा सत्सत्समस्ता क्रिया दिव्या त्वं च निरामयत्व निखिलाभीष्टार्थसम्पत्तयः भूतानां भवदिच्छयैव भगवन्
जायन्त एवानिशम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् योगैश्वर्य समस्तदानपरता श्रद्धात्मभक्तिर्दृढा वैराग्यं परमं महेश परमे धर्मे मतेश्चारुता भूतानां भवतः प्रसादत इमे जायन्त एव ध्रुवम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् नालं चालयितुं तृणं च पवनः शम्भो त्वदाज्ञां विना दग्धुं तं न समर्थ एव हुतभोक् शक्रोऽपि नो वज्रतः शक्तः छेत्तुमपि प्रभो जगदिदं सर्वं त्वदाज्ञावशम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् चित्तं चेतयते मनश्च सकलम् संकल्पयत्याज्ञया सर्वार्थानभिमन्यते ननु महादेवाज्ञया हंकृते स्वे स्वे त्विन्द्रियवर्ग एव विषयेत् छास्ते तवैवाज्ञया कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् ब्रह्मा सृष्टिकरो हरिः स्थितिकरो रुद्रस्तु कालात्मकः संहर्ता जगतं श्रियं जनयति श्रीयुग्मवेद्यां पुमान् गायत्री च तवाज्ञयैव नरकात् संतारयत्याश्रितान् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् वायुर्वाति तवाज्ञया शशिरवि नित्यं जगद्भासकौ आहारं पचते च कुक्षिसदने वह्निः सदा प्राणिनां देवानां वहति वहव्यमपि यः पाकं करोत्यत्ययः कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि माम् भूतान्याप इहाज्ञयैव भवतः संजीवयन्ते प्रभो वाचा वाग्विपुलं ददाति जगतां यत्तेऽखिलं
पुन्नवः भूतानामवकाशदं त्रिजगतां शीतोष्णशङ्कास्पदः कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि मां सेन्द्राः सर्वसुरासुरादय इह त्वच्छासने संस्थिताः ब्रह्माण्डानि आत्मवस्तुनि परे संधारकाः सन्ततं त्रैलोक्यानुगतानपि सुबहोऽन्याज्ञा वशा देवते कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि मां हर्तासौ महदादिकं प्रकृतिरप्याज्ञावशा ते विभो कालश्च प्रकृतिः पुरुषो एत् ये तत्त्रयं सर्वदा शम्भो देव भव त्वमेव च तथा भूतं भविष्यद्भवम् कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि मां त्वयोपरि घृतं तव महाब्धिलीलार्थमेव त्वयोन् न ते प्रेरणयैव ते तच्च विषयेष्वत्र प्रवृत्तं जगत् तापश्चापि रवे समस्त जगतां दुःखार्तिहारिण प्रभो कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि मां बन्धच्छेदविदौ त्वमेव भुवनेश वेकः समर्थो भवे त्वं पाशैर्भव बन्धमेतदखिलं कर्मच्छलेनापि च शम्भो त्वां शरणागतं करुणया त्वं शङ्करो येन वा कारुण्याकर भोः पितः पशुपते दोषाकरं पाहि मां महामूर्ते महादेव त्वन्मूर्तौ सर्वदेवता यथा बीजाङ्कुरोत्पत्तिः यथेदं त्वय्यवस्थितं जगज्जालमिदं शम्भो सचुरासुरमानुषं नित्यनिर्मायनिरूप दुरन्दरसुनिर्मलं मनोवाचां सुदूरात्मन् परमेश नमोऽस्तु ते त्वत्तः सर्वं त्वया सर्वं त्वं सर्वं सर्वगोसि च नमस्ते देवदेवेश सर्वकारणकारण कर्तव्य च दयादिने करुणाकर शंकर सर्वापराधं मे देव क्षमस्व जगतां पते तव रूपं जगच्छम्भो अष्टमूर्तिरनीश्वर पिता त्वमेव भगवन् माता साक्षादुमायत
क्षमस्वागो ममेदनीं बहुनोक्तेन किं प्रभो त्वयि भक्तिं महादेव दृढां देहे मृडाव्यय। स्कन्द उवाच इत्युक्तां मुनिवचस्तुतिं महेशः श्रुत्वा चागकुमारिकायुतो हरस्तं दत्त्वा रूपमपार दिव्यगणपस्येन्द्राधिपत्यं ददौ। तेनैवोत्तमसद्विजेन विहरत् कैलासमालौ शिव। यस्त्वेतच्छृणुयात् पठेन शम्भो स्तव्यानां परमः स्तवोऽयमेष तुष्ट्यै। सोऽन्ते चाप्यचिरेण भृङ्गितुल्यः पादाब्जे परमेश्वरस्य युक्तभृङ्गः। इति शिवरहस्यान्तर्गते शिवाख्ये भृङ्गीकृत शिवक्षमास्तोत्रम् सम्पूर्णम्।